नमो नमः। नवमी कक्षायाः मणिका इति अभ्यासपुस्तकस्य अनुशिक्षणे स्वागतम्। अत्र वर्णानाम् उच्चारणम्, उच्चारणस्थानं च इति विषयं पठामः। संस्कृतभाषा सुव्यवस्थिता भाषा इति वयं वदामः। संस्कृतस्य वर्णाः अपि सुव्यवस्थितरूपेण निबद्धाः सन्ति। संस्कृतवर्णानां वर्गीकरणम् अत्यन्तं वैज्ञानिकरीत्या कृतम् अस्ति। तत् कथमिति अवलोकयामः। संस्कृतभाषायाः वर्णानाम् उच्चारणं कर्तुं कण्ठात् मुखपर्यन्तम् 8 स्थानानाम् आवश्यकता भवति। वर्णानाम् उच्चारणस्थानानि अलिजिह्वा, स्निग्धतालु, कठिनतालु, मूर्धा, श्वासमार्गः, दन्तमूलम्, ओष्ठौ, दन्ताः। प्रत्येकस्य वर्णस्य उच्चारणसमये यद् अङ्गम् अधिकं सक्रियं भवति तद् उच्चारणस्थानं भवति। अधुना प्रत्येकं वर्णम् उच्चार्य वयम् अनुभवामः। सर्वप्रथमं स्वरवर्णानाम् उच्चारणस्थानानि कानि इति पश्यामः। पश्यन्तु, अ इति स्वरवर्णः। पुनः उच्चरामि, अ अ अ। अस्य वर्णस्य उच्चारणे कण्ठस्य आवश्यकता अस्ति। अ इति वर्णस्य उच्चारणे कण्ठः अधिकः सक्रियः भवति। अतः अ वर्णस्य उच्चारणस्थानं कण्ठः अस्ति। इदानीम् आ इति उच्चारयामि। आ। पुनः शृण्वन्तु, आ आ आ। आ वर्णस्य उच्चारणे अपि कण्ठः एव सक्रियः भवति। अतः आ वर्णस्य उच्चारणस्थानम् अपि कण्ठः अस्ति। इदानीम् इ इति उच्चारयामि। इ इति। पश्यन्तु, इ इ इ। इ वर्णस्य उच्चारणे जिह्वायाः स्थितिम् अवलोकयतु। जिह्वा तालु स्पृशति किल? अतः वक्तुं शक्नुमः यत् इ वर्णस्य उच्चारणे तालु अधिकं सक्रियं भवति। अतः इ वर्णस्य उच्चारणस्थानं तालु अस्ति। एवमेव ई कारस्य स्थानम् अपि तालु एव अस्ति। ई ई ई इति उच्चारणं कृत्वा अवलोकयन्तु। ई वर्णस्य उच्चारणे अपि तालुस्पर्शः भवति किल? अतः ई वर्णस्य उच्चारणस्थानम् अपि तालु एव अस्ति। इदानीम् उ ओ इति वर्णद्वयस्य उच्चारणं करोमि। उ ओ। उ वर्णस्य तथा उ वर्णस्य उच्चारणे किम् अङ्गम् अधिकं सक्रियं भवति? उ ओ इति वर्णयोः उच्चारणे ओष्ठौ अधिकौ सक्रियौ भवतः। अतः उ वर्णस्य च उच्चारणस्थानम् ओष्ठौ स्तः। इदानीं ऋ इति उच्चारयामि। ऋ ऋ इति। पुनः उच्चरामि, ऋ ऋ ऋ ऋ वर्णद्वयस्य उच्चारणे जिह्वास्पर्शः कुत्र भवति इति अवलोकयन्तु। ऋ वर्णस्य उच्चारणे मूर्धायाः स्पर्शः भवति। अतः वदामः ऋ ऋ इति वर्णयोः उच्चारणस्थानं मूर्धा अस्ति। इदानीं लृ इति उच्चारयामि। लृ इति। लृ वर्णस्य उच्चारणे जिह्वास्पर्शः कुत्र भवति? लृ वर्णस्य उच्चारणे जिह्वायाः स्पर्शः दन्तेषु भवति।
अतः लृ वर्णस्य उच्चारणस्थानं दन्ताः इति वदामः। इदानीम् ए इति उच्चारयामि। ए ए ए इति। पश्यन्तु, एकारस्य उच्चारणे कण्ठस्य सक्रियता अस्ति। जिह्वायाः तालुस्पर्शः अपि भवति। ए वर्णस्य उच्चारणे कण्ठतालुनौ अधिकौ सक्रियौ भवतः। अतः ए वर्णस्य उच्चारणस्थानं कण्ठतालुनौ इति वदामः। इदानीम् ऐ इति उच्चारयामि। ऐ ऐ ऐ वर्णस्य उच्चारणे अपि कण्ठतालुनोः सक्रियता अस्ति किल, अतः उच्यते ऐ वर्णस्य उच्चारणस्थानं कण्ठतालुनौ इति। इदानीम् अवलोकयामः ओ इति वर्णस्य उच्चारणस्थानम्। ओकारस्य उच्चारणं करोमि। ओ ओ ओ इति। ओ वर्णस्य उच्चारणे किम् अङ्गम् अधिकं सक्रियं भवति? ओ वर्णस्य उच्चारणे कण्ठः ओष्ठौ च अधिकौ सक्रियौ भवतः। अतः ओ वर्णस्य उच्चारणस्थानं कण्ठ ओष्ठौ स्तः। इदानीम् औ इति उच्चारयामि। औ औ इति। औ वर्णस्य उच्चारणे किम् अङ्गम् अधिकं सक्रियं भवति? औ वर्णस्य उच्चारणे अपि कण्ठ ओष्ठौ एव अधिकौ सक्रियौ भवतः। अतः औ वर्णस्य उच्चारणस्थानं कण्ठ ओष्ठौ स्तः। एवं प्रकारेण स्वराक्षराणाम् उच्चारणस्थानानि एवं सन्ति। अ आ वर्णयोः कण्ठः, इ ई वर्णयोः तालु, उ ऊ वर्णयोः ओष्ठौ, ऋ ऋ वर्णयोः मूर्धा, लृ वर्णस्य दन्ताः, ए ऐ वर्णयोः कण्ठतालुनौ, ओ औ वर्णयोः कण्ठ ओष्ठौ च स्थानानि भवन्ति। इदानीं व्यञ्जनानाम् उच्चारणस्थानानि अवलोकयामः। अहं कवर्गस्य वर्णान् उच्चारणं करोमि। क ख ग घ ङ। एतेषाम् उच्चारणसमये जिह्वायाः मूलभागे अर्थात् कण्ठभागे स्पन्दनं भवति खलु, अतः कवर्गस्य उच्चारणस्थानं कण्ठः अस्ति। अतः एते वर्णाः कण्ठ्याः इति उच्यन्ते। च वर्गस्य वर्णानाम् उच्चारणम्। पश्यन्तु, अहं च वर्गस्य वर्णान् उच्चारयामि। अवधानेन शृण्वन्तु। च छ ज झ ञ इति। च छ ज झ ञ इति। एतेषां वर्णानाम् उच्चारणे किम् अङ्गम् अधिकं सक्रियं भवति? च छ ज झ ञ इति। एतेषां वर्णानाम् उच्चारणसमये तालु अधिकं सक्रियं भवति। अतः चवर्गस्य उच्चारणस्थानं किमस्ति? चवर्गस्य उच्चारणस्थानं तालु अस्ति। तवर्गस्य वर्णानाम् उच्चारणम्। अहं तवर्गस्य वर्णान् उच्चारयामि। ध्यानेन शृण्वन्तु। त थ द ध न इति। तवर्गस्य वर्णानाम् उच्चारणकाले किम् अङ्गम् अधिकं सक्रियं भवति? तवर्गस्य उच्चारणकाले दन्ताः अधिकाः सक्रियाः भवन्ति। तवर्गस्य वर्णानाम् उच्चारणस्थानं किमस्ति? तवर्गस्य वर्णानाम् उच्चारणस्थानं दन्ताः सन्ति। पवर्गस्य वर्णानाम् उच्चारणम्। पश्यन्तु, अहं पवर्गस्य वर्णान् उच्चारयामि। प फ ब भ म।
पवर्गस्य वर्णानाम् उच्चारणसमये किम् अङ्गम् अधिकं सक्रियं भवति? पवर्गस्य वर्णानाम् उच्चारणसमये ओष्ठौ अधिकौ सक्रियौ भवतः। पवर्गस्य वर्णानाम् उच्चारणस्थानं किमस्ति? पवर्गस्य वर्णानाम् उच्चारणस्थानम् ओष्ठौ स्तः। एतां तालिकां पश्यन्तु। अत्र वर्गीयव्यञ्जनानाम् उच्चारणस्थानानि दत्तानि सन्ति। यथा कवर्गस्य वर्णानाम् उच्चारणस्थानं कण्ठः अस्ति। चवर्गस्य वर्णानाम् उच्चारणस्थानं तालु अस्ति। टवर्गस्य वर्णानाम् उच्चारणस्थानं मूर्धा अस्ति। तवर्गस्य वर्णानाम् उच्चारणस्थानं दन्ताः सन्ति। पवर्गस्य वर्णानाम् उच्चारणस्थानं ओष्ठौ भवतः। अवर्गीयव्यञ्जनानि अन्तःस्थाः य ऋ ल व एते सन्ति। ऊष्माणः श ष स ह एते सन्ति। एतेषाम् उच्चारणम् अवलोकयामः। पश्यन्तु। अहं य इति वर्णम् उच्चारयामि। य य य य उच्चारणसमये जिह्वायाः तालुस्पर्शः भवति किल? अतः य वर्णस्य उच्चारणस्थानं तालु अस्ति। अधुना उच्चारामि ऋ ऋ ऋ ऋ उच्चारणसमये जिह्वास्पर्शः कुत्र भवति? मूर्धा अधिका सक्रिया भवति। अतः ऋ वर्णस्य उच्चारणस्थानं मूर्धा अस्ति। अधुना उच्चारामि ल ल ल उच्चारणसमये जिह्वास्पर्शः कुत्र भवति? ल उच्चारणसमये दन्तस्पर्शः भवति। अतः ल वर्णस्य उच्चारणस्थानं दन्ताः सन्ति। अधुना उच्चारामि व व व उच्चारणसमये किम् अङ्गम् अधिकं सक्रियं भवति? व वर्णस्य उच्चारणसमये दन्त ओष्ठौ अधिकौ सक्रियौ भवतः। अतः व वर्णस्य उच्चारणस्थानं किमस्ति? व वर्णस्य उच्चारणस्थानं दन्त ओष्ठौ स्तः। पश्यन्तु। श वर्णस्य उच्चारणसमये जिह्वा किम् अङ्गं स्पृशति? श वर्णस्य उच्चारणसमये जिह्वा तालु स्पृशति। अतः श वर्णस्य उच्चारणस्थानं तालु अस्ति। श उच्चारणसमये जिह्वा कुत्र स्पृशति? श उच्चारणसमये जिह्वा मूर्धां स्पृशति। अतः श वर्णस्य उच्चारणस्थानं मूर्धा अस्ति। स वर्णस्य उच्चारणसमये किम् अङ्गम् अधिकं सक्रियं भवति? स उच्चारणसमये दन्ताः अधिकाः सक्रियाः भवन्ति। अतः स वर्णस्य उच्चारणस्थानं दन्ताः सन्ति। इदानीं ह इति उच्चारयामि। ह ह उच्चारणसमये किम् अङ्गम् अधिकं सक्रियं भवति? ह उच्चारणसमये कण्ठः अधिकः सक्रियः भवति। अतः ह वर्णस्य उच्चारणस्थानं कण्ठः अस्ति। वर्गीयव्यञ्जनेषु कवर्गस्य वर्णान् पश्यामः। क ख ग घ ङ। चवर्गस्य वर्णान् पश्यामः। च छ ज झ ञ। टवर्गस्य वर्णान् पश्यामः। ट ठ ड ढ ण। तवर्गस्य वर्णान् पश्यामः। त थ द ध न। पवर्गस्य वर्णान् पश्यामः। प फ ब भ म। अत्र पञ्चवर्गाः सन्ति। इदानीम् एतेषां पञ्चवर्गाणाम् अन्तिमवर्णान् पश्यामः। कवर्गस्य अन्तिमवर्णः ङ इति वर्तते। चवर्गस्य अन्तिमवर्णः ञ इति अस्ति।
टवर्गस्य अन्तिमवर्णः न इति अस्ति। तवर्गस्य अन्तिमवर्णः न इति अस्ति। पवर्गस्य अन्तिमवर्णः म इति वर्णः अस्ति। इदानीम् एतेषां पञ्चवर्णानाम् उच्चारणस्थानानि पश्यामः। नासिक्यवर्णेषु प्रथमः वर्णः ङ इति अस्ति। ङ ङ ङ। अस्य उच्चारणस्थानं नासिकया सह कण्ठः अस्ति। द्वितीयः वर्णः ञ इति अस्ति। ञ ञ ञ। अस्य उच्चारणस्थानं नासिकया सह तालु वर्तते। तृतीयः वर्णः न इति अस्ति। न न न। अस्यापि उच्चारणस्थानं नासिकया सह मूर्धा अस्ति। चतुर्थः वर्णः न इति अस्ति। न न न। अस्य उच्चारणस्थानं नासिकया सह दन्ताः सन्ति। पञ्चमः वर्णः म इति अस्ति। म म म। अस्यापि उच्चारणस्थानं नासिकया सह ओष्ठौ स्तः। यस्य वर्णस्य उच्चारणं मुखेन सह नासिकया अपि क्रियते तादृशः वर्णः नासिक्यः भवति। ङ ञ न न म। एते वर्णाः अपि मुखेन सह नासिकया उच्चार्यन्ते। अतः एते वर्णाः नासिक्याः इति कथ्यन्ते। अधुना एतां तालिकां पश्यन्तु। अत्र वर्णस्य उत्पत्तिस्थानम्, उच्चारिताः वर्णाः, स्थानजन्यवर्णस्य नाम इति स्तम्भाः सन्ति। उच्चारिताः वर्णाः इत्यत्र स्वराः, वर्गीयव्यञ्जनानि, अवर्गीयव्यञ्जनानि इति विभागाः सन्ति। अत्र प्रथमस्तम्भे वर्णस्य उत्पत्तिस्थानं दत्तम् अस्ति, कण्ठः इति। कण्ठस्य सहाय्येन के वर्णाः उच्चारिताः भवन्ति? अत्र स्वरवर्णेषु अ आ कण्ठस्थानेन उच्चार्येते। व्यञ्जनवर्णेषु कवर्गः तथा हकारः इति ऊष्मावर्णः कण्ठेनैव उच्चार्यते। अत्र अ आ क ख ग घ ङ ह इति व्यञ्जनानि कण्ठेनैव उच्चार्यन्ते। कण्ठ्याः इति एतेषां वर्णानां नाम अस्ति। द्वितीयम् उच्चारणस्थानं तालु अस्ति। तालु सहाय्येन द्वौ स्वरवर्णौ इ तथा ई उच्चार्येते। व्यञ्जनवर्णेषु च छ ज झ ञ तथा यकारशकारौ तालुना उच्चार्यन्ते। अतः एते वर्णाः तालव्याः इत्यपि उच्यन्ते। तृतीयम् उच्चारणस्थानं मूर्धा अस्ति। मूर्धा सहाय्येन ऋकारः ऋकारः चेति स्वरवर्णद्वयम् उच्चार्यते। व्यञ्जनेषु ट ठ ड ढ न तथा ऋ एवं ष एते वर्णाः मूर्धया उच्चार्यन्ते। अतः एते वर्णाः मूर्धन्याः इत्यपि कथ्यन्ते। चतुर्थम् उच्चारणस्थानं दन्ताः सन्ति। स्वरेषु लृ वर्णः, व्यञ्जनेषु तवर्गः, लकारः, सकारः च दन्तैः उच्चार्यन्ते। व्यञ्जनेषु त थ द ध न तथा ल एवं स एते वर्णाः दन्तैः उच्चार्यन्ते। अतः एते वर्णाः दन्त्याः इत्यपि कथ्यन्ते।
पञ्चमम् उच्चारणस्थानम् ओष्ठौ स्तः। ओष्ठाभ्याम् उकारः ऊकारः च उच्चार्यते। व्यञ्जनेषु प फ ब भ म एते वर्णाः ओष्ठाभ्याम् उच्चार्यन्ते। अतः एते वर्णाः ओष्ठ्याः इत्यपि कथ्यन्ते। षष्ठम् उच्चारणस्थानं कण्ठोष्ठम् अस्ति। कण्ठोष्ठाभ्याम् ओकारः औकारः च उच्चार्यते। अतः ओ तथा औ वर्णौ कण्ठोष्ट्यौ इत्यपि कथ्येते। सप्तमम् उच्चारणस्थानं कण्ठतालुनी स्तः। कण्ठतालुभ्यां केवलं ये ए इति द्वौ स्वरवर्णौ उच्चार्येते। अतः इमौ वर्णौ कण्ठतालव्यौ इत्यपि उच्येते। अष्टमम् उच्चारणस्थानं दन्त ओष्ठौ स्तः। दन्त ओष्ठाभ्यां केवलं व इति एकः एव व्यञ्जनवर्णः उच्चार्यते। अतः व वर्णः दन्तोष्ठ्यः इत्यपि उच्यते। एतावता वयं वर्णानाम् उच्चारणविषयं पठितवन्तः। वर्णसंयोगः इति अग्रिमे भागे मिलामः। धन्यवादः।